간다야 શ્રી ગણેશાય મંગલમ લંબોધરાય જાન્ધાય ચંદ્રગરવાભാരിને ગજાનેનાય પ્રભવે શ્રી ગણેશાય મંગલમ पञ्चहस्ताय वन्द्याय पाशाङ्गुशधराय च श्रीमदे गजकन्माय श्रीगणेशाय मङ्गलं बालाय हैरम्माय महा कडाय गुवाहाय श्रीगणेशाय मङ्गलं कृष्णीशृङ्गाय याचिताय क्षिप्राविष्टात् तदायिनी सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गळम् विलम्बि यज्ञसोदाय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारोधगात्रे श्री श्रीगणेशाय मङ्गलं सिन्दूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं वि विघ्नहर्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय कदन्दाय श्रीगणेशाय मङ्गळं समस्तगणनाथाय विष्णुवेदूमगे ददे त्रयक्षाय फलत् चन्द्राय श्रीगणेशाय मंगलम् चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय पूजाय श्रीगणेशाय मंगलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणि उद्दण्डदण्ठरूपाय श्रीगणेशाय मङ्गलं कष्टाहर्ते द्विदेहाय जयदायिनी विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवर्धनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गळं श्रीराजराजसेव्याय श्रीगणेशायम् कण्ठप्रेमपुत्राय गवी मां गवासिनि द्वां त्रिशं रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकदारिणि वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वाभहारिणे गजानराय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्गुशधराय च श्रीमदे गजकन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय बालाय हैरम्माय महात्मने निकटाय गुवाहाय श्रीगणेशाय मङ्गलं कृष्णीशृङ्गाय अजिताय क्षिप्राविष्टात् सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलम् विलम्बि यज्ञसोदाय सर्वविघ्ननिवारिणे दुर्वादलसुपूज्याय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारोधगात्रे श्रीश्रीगणेशाय मङ्गलं सिन्दूरारम्यवर्माय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळम् विघ्नहते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय कदन्धाय श्रीगणेशाय मङ्गलं समस्तगणनाय विष्णुवेदूमगे ददे त्रयक्षाय फल चन्द्राय श्रीगणेशाय मङ्गलं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय कूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणि उद्घण्डधण्ठरूपाय श्रीगणेशाय मङ्गलं कष्टाहर्त्रे द्विदेहाय भक्तिष्ठ विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवर्दनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गळं श्रीराजराजसेव्याय श्रीगणेशाय मम् श्रीकण्ठप्रेमपुत्राय गविमगवासिनि द्वां त्रिशंरूपरुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकदारिणे वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वाभहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गळं पञ्चहस् पायवन्द्याय पाशाङ्कुशधराय च श्रीमदे गजगन्माय श्रीगणेशाय मङ्गलं द्वै मातुराय बालाय हैरम्मायमः कडाय गुवाहाय श्रीगणेशाय मङ्गलं कृष्णशृङ्गाय अचिताय क्षिप्राविष्टा तदायिनी सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गळम् विलम्बि यज्ञसूदाय सर्वविघ्ननिवारिणि दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारोधगात्रे श्री श्रीगणेशाय मङ्गलं सिन्धूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय कदन्दाय श्रीगणेशाय मङ्गलं समस्तगणनाथाय विष्णुवेदूमखे त्रयक्षाय फलत् चन्द्राय श्रीगणेशाय मङ्गलं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय कूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणि उद्दण्ठदण्ठरूपाय श्रीगणेशाय मंगलं कष्टाहर्त्रे द्विदेहाय भक्तिष्ठजयदायिनी विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय निगुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डासुपुत्राय प्रसन्नवर्दनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलं श्रीराजराजसेव्याय श्रीगणेशाय कण्ठप्रेमपुत्राय गवी मां गवासिनि द्वां त्रिशंरूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वाभहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाङ्गुशधराय च श्रीमदे गजकन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय बालाय हैरम्माय महात्मनि कडाय गुवाहाय श्रीगणेशाय मङ्गळं पृष्णृङ्गाय अचिताय क्षिप्रावेष्टा तदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्ग विलम्बि यज्ञसोदाय सर्वविघ्ननिवारिणे दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारोधगात्रे श्री श्रीगणेशाय मङ्गलं सिन्दूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय कदन्दाय श्रीगणेशाय मङ्गलं समस्तगणनाधाय विष्णुवेदूमके त्रयक्षाय फल चन्द्राय श्रीगणेशाय मङ्गलं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय पूजाय श्रीगणेशाय मङ्गलं तुण्डिने कफिलाख्याय श्रेष्ठाय ऋणहरिणि उत्थण्ठरूपाय श्रीगणेशाय मङ्गळं कष्टाहर्ते द्विदेहाय भक्तेष्ट जयदायिनी विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीचामुण्डासुपुत्राय प्रसन्नवर्धनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलं श्रीराजराजसेव्याय श्रीगणेशाय